अभिवादये अहमस्मि गवीश द्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। महाराष्ट्र विधानसभायाम् अद्य प्रभृति समारभेत त्रिदिवसीयं विशेषसत्रम्। डिसेम्बर् मासस्य 9 दिनाङ्के भविष्यति विधानसभाध्यक्षस्य चयनम्। फडणवीसः उक्तवान् डिसेम्बर् मासस्य 9 दिनाङ्कात् पूर्वं भविष्यति मन्त्रिमण्डलस्य विस्तारः। बांग्लादेशे हिंदू समुदाये प्रवर्तमानं हिंसादिकृत्यमालक्ष्य भारतपरतया कठोरः पदक्षेपः। विदेश सचिवः विक्रममिस्त्री डिसेम्बर् मासस्य 9 दिनाङ्के बांग्लादेशं गमिष्यति। अनेकेषु प्रकरणेषु तत्र भविष्यति चर्चा। विदेशमन्त्री डॉक्टर एस जयशंकरः अस्ति कतरयात्रायां। दोहा फोरम इत्यत्र उपवेशने सहभागितां कुर्यात् असौ। नवाचारे अनिवार्यता विषयिणी भवेत् चर्चा। सीरिया इत्यत्र विद्रोहिभिः कृतः 3 महानगरेषु अधिकारः। अथ होम्स इति महानगरं यावत् प्राप्तुं दृढं संसूचितम्। भारतेन स्वीयनागरिकाः सीरिया यात्रां न कर्तुं परामृष्टाः। एडिलेड् इत्यत्र प्रवर्तमानायाः निकषस्पर्धायाः द्वितीये दिने ऑस्ट्रेलिया-दलम् एकस्तोभहानौ 86 धावनाङ्केभ्यः अग्रे क्रीडेत्। तावत् भारतेन स्वीय प्रथमे पर्याये 80+ धावनाङ्काः एव समर्जिताः। अथ वार्ताः विस्तरेण। महाराष्ट्र विधानसभायाः त्रिदिवसीयं विशेषसत्रम् अद्य प्रभृति मुम्बै इत्यत्र समारब्धः भवेत्। एतस्मिन् विशेषसत्रे नवनिर्वाचिताः विधायकाः शपथग्रहणं कुर्युः अथ अध्यक्षचयनमपि कुर्युः। इतः पूर्वं भाजपेति दलेन वरिष्ठः नेता कालिदास कोलम्बकरः अस्थायी अध्यक्षः नियुक्तः। असौ एव 88+ संख्याकानां नवनिर्वाचितानां विधायकानां पदस्य गोपनीयतायाः च शपथं कारयेत् अथ विधानसभायाः अध्यक्षस्य निर्वाचनमपि कारयेत्। नवनिर्वाचितानां विधायकानां शपथग्रहणं तावत् अद्य श्वः च भवेत्। अध्यक्षचयनं तु सोमवासरे भविष्यति। तदनन्तरं देवेन्द्र फडणवीसस्य नेतृत्वयुतं महायुति प्रशासनं विश्वासमतम् अवाप्स्यति। अवधेयं यत् राज्यस्य विधानसभायाः च शीतकालिकं सत्रं डिसेम्बर् मासस्य 16 दिनाङ्कतः 21 दिनाङ्कं यावत् नागपुरे आयोक्ष्यते। महाराष्ट्र राज्यस्य विधानसभायां निर्वाचितः वरिष्ठनेता कालिदास कोलम्बकरः अस्थायी अध्यक्षः जातः। तत्रत्यः राज्यपालः CP राधाकृष्णन् इत्यसौ मुम्बै स्थितायां विधानसभायां तस्मै शपथवचनं दापितवान्। शपथावधौ महाराष्ट्रराज्यस्य मुख्यमन्त्री देवेन्द्र फडणवीसः अपि उपस्थितः आसीत्। विदितमेव यत् कालिदास कोलम्बकरः भारतीय जनता पार्टी इत्येतस्य दलस्य वरिष्ठनेता अस्ति इति। भारतस्य पूर्वोत्तरभागे स्थितानाम् 8 राज्यानाम् आर्थिक सामाजिक सांस्कृतिक समृद्धिपरस्य अष्टलक्ष्मी-महोत्सवस्य उद्घाटनं प्रधानमन्त्री नरेन्द्र मोदी कृतवान्। रिक्थप्रदर्शकः अयं महोत्सवः नवदिल्ल्याः प्रगतिमैदानस्थिते भारतमण्डपम् इत्यत्र आयोज्यते। हर्षविषयः एषः यत् एतादृशः महोत्सवः प्रप्रथमतया आयोज्यमानः अस्ति, यत्र पूर्वोत्तरभागे स्थितानां सर्वेषां राज्यानां पारंपरिककलानां शिल्प सांस्कृतिकपरम्पराणां प्रदर्शनं क्रियमाणमस्ति। प्रधानमन्त्री उद्घाटनानन्तरं तत्र विविधहस्तशिल्पकलाः नैकाः कलाकृतीः च अवलोकितवान्। पूर्वोत्तरवर्तिभिः सर्वैः राज्यैः तत्र प्रधानमन्त्रिणे विशेषोपायनानि प्रदत्तानि। 8 राज्यानां मृत्तिका अथ तस्याम् आरोपितेन अश्वत्थवृक्षेण प्रधानमन्त्रिणः सम्माननं तत्र जातम्। प्रधानमन्त्री कार्यक्रमे उक्तवान् यत् अयं कालः भव्यस्य पूर्वोत्तरभारतस्य अस्ति। एतस्मिन् च काले अष्टलक्ष्मी-महोत्सवः प्रामुख्यं सम्पादयेत् इति। अष्टलक्ष्मी महोत्सव नॉर्थ ईस्ट के बेहतर भविष्य का उत्सव है। ये विकास के नूतन सूर्योदय का उत्सव है, जो विकसित भारत के मिशन को गति देने वाला है। आज नॉर्थ ईस्ट में
इन्वेस्टमेंट के लिए इतना उत्साह है। बीते एक दशक में हम सब ने नॉर्थ ईस्ट रीजन के विकास की एक अद्भुत यात्रा देखी है, लेकिन यहां तक पहुंचना सरल नहीं था। नॉर्थ ईस्ट के राज्यों को भारत की ग्रोथ स्टोरी के साथ जोड़ने के लिए हमने हर संभव कदम उठाए हैं। लंबे समय तक हमने देखा है कि विकास को भी कैसे वोटों की संख्या से तोला गया। नॉर्थ ईस्ट के राज्यों के पास वोट कम थे, सीटें कम थी, इसलिए पहले की सरकारों द्वारा वहां के विकास पर भी ध्यान नहीं दिया गया। ये अटल जी की सरकार थी जिसने नॉर्थ ईस्ट के विकास के लिए पहली बार अलग मंत्रालय बनाया। स्मारक प्रैषचिटिका संग्रहणं तत्र प्रथमतया प्रधानमन्त्रिणा विमोचितम्। असौ तत्र विगतदशके तदीय प्रशासनेन कृतानां सम्पर्कनिर्मितिपराणां कार्याणामपि उल्लेखं कृतवान्। उपराष्ट्रपतिः राज्यसभायाः अध्यक्षः च जगदीप धनखडवर्यः राज्यसभायां रोक्कधनसङ्ग्रहस्य उपलब्धिविषये ज्ञापितवान्। असौ उक्तवान् यत् परह्यः राज्यसभायाः कार्यजातस्य स्थगनात् परं सदनस्य यथाक्रमपरीक्षणक्रमे सुरक्षाधिकारिभिः 22,200 इत्येतस्याः आसन्दसङ्ख्यायाः रोक्कधनसङ्ग्रहस्य उपलब्धिः जाता। वस्तुतः एषा च आसन्दसङ्ख्या काङ्ग्रेस्दलीयाय अभिषेक मनु सिंघवी इत्येतस्मै आवण्टिता अस्ति। This is a routine anti-sabotage check which takes place. When it was brought to my notice, I thought someone would come to reclaim it. Since nothing happened since this morning, we are, number one, I am not aware. You can't make out from the look currency notes whether they are fake or not. Apparently, denomination is 500 rupees. Word appears to be physically of 100 notes. But all these are subject to serious investigation. राज्यसभायाः अध्यक्षेण तावत् एतस्मिन् विषये समग्रान्वीक्षणस्य आश्वासनं प्रदत्तमस्ति। राज्यसभायां रोक्कधनसङ्ग्रहस्य उपलब्धिविषये तावत् काङ्ग्रेस्दलाध्यक्षेण मल्लिकार्जुन खड्गे इत्येतेन उक्तं यत् राज्यसभाध्यक्षः एतस्मिन् प्रकरणे अन्वीक्षणाय आदिष्टमस्ति, अथ च वयं तस्मिन् साकल्येन विश्वसिमः इति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः मयूरभञ्जयात्राक्रमे स्थानीयबालान् अमिलत्। ध्यातव्यमस्ति यत् राष्ट्रपतिना मयूरभञ्जतः एव स्वीया विद्यालयीया शिक्षा अधिगता आसीत्। असौ तत्र छात्रैः सह स्वानुभवान् अपि संविभाजितवती। बांग्लादेशे हिन्दुसमुदाये प्रवर्तमानं हिंसादिकृत्यमालक्ष्य भारतपक्षतः कठोरः पदक्षेपः विहितः अस्ति। विदेशसचिवः विक्रममिस्त्रिः डिसेम्बर मासस्य 9 दिनाङ्के तावत् बांग्लादेशं गमिष्यति। असौ तत्र अनेकेषु प्रकरणेषु विशिष्य हिन्दुसमुदाये प्रवर्तमानं हिंसादिकृत्यं समापयितुं चर्चां कुर्यात् इति समाकल्यते। विदेशमन्त्री डॉ एस जयशंकरः कतर यात्रायाम् अस्ति। दोहा फोरम इत्यत्र उपवेशने असौ सहभागितां कुर्यात्। नवाचारे अनिवार्यता विषयिणी स्यात् तत्र विशेषचर्चा, यत्र 7 राष्ट्राध्यक्षाः, 7 प्रशासनप्रमुखाः, 15 विदेशमन्त्रिणः च सहभागं कर्तुं सिद्धाः सन्ति। तत्र तावत् गाजा सीरियादिसम्बद्धेषु प्रकरणेषु अपि चर्चा स्यात्। सीरिया इत्यत्र विद्रोहिभिः 3 महानगरेषु अधिकारः कृतः अस्ति। तत्रत्ये तृतीये बृहति नगरे नाम होम्स इत्यत्र विद्रोहिणः प्रविष्टाः इत्यपि तत्पक्षतः सूचितं गतमस्ति। एतन्मध्ये भारतेन तावत् स्वनागरिकाः सीरिया यात्रां न कर्तुं परामृष्टाः सन्ति।
भारत ऑस्ट्रेलिया देशयोः मध्ये जायमानायाः क्रिकेट क्रीडायाः पञ्चनिकषस्पर्धा समन्वितायाः शृङ्खलायाः अहोरात्रात्मिक्याः द्वितीयनिकषस्पर्धायाः प्रथमदिवसस्य अवसानकाले ह्यः ऑस्ट्रेलियादलेन एकस्तोभहानिपुरस्सरं 86 धावनाङ्काः अर्जिताः। ततः पूर्वं भारतेन स्वीये प्रथमे पर्याये 80 धावनाङ्काः एव समर्जिताः। भारतीयदलपक्षतः नीतीशकुमाररेड्डिः सर्वाधिकान् 240 धावनाङ्कान् समर्जितवान्। अन्ये च सर्वे भारतीयवेल्लकाः स्वकीर्त्यनुसारेण प्रदर्शनं कर्तुं शक्तवन्तः। ऑस्ट्रेलियादलाय तीव्रकन्दुकक्षेपकः मिचेल स्टार्क इत्यसौ 6 संख्याकान् भारतीयवेल्लकान् बहिष्कृतवान्। अन्तरेकोनविंशतिवर्षदेशीयं भारतीयक्रिकेट्दलम् एशिया कप इत्येतस्याः प्रतियोगितायाः अन्त्यनिर्णायके च चक्रे प्रवेशम् आप्तवत्। उपान्त्यचक्रे ह्यः तावत् भारतीयदलेन श्रीलङ्कादलं 7 स्तोभरक्षापुरस्सरं पराजितम्। भारतीयदलेन 73 धावनाङ्कानां विजयिलक्ष्यं 3 स्तोभहानिपुरस्सरमेव अधिगतम्। तावत् अन्तरेकोनविंशतिवर्षदेशीयान् एशिया कप इत्येतस्याः प्रतियोगितायाः अन्त्यनिर्णायके च चक्रे भारतीयं दलं बाङ्ग्लादेशदलं सम्मुखीकुर्यात्। प्रियदर्शकाः, अद्य सायं यथासमयं 6:30 भवन्तः वार्तावल्याः अभिनवम् अङ्कं द्रष्टुं शक्नुवन्ति इति वयं भवतः सर्वान् स्मारयामः। अधुना पश्यन्तु एतदङ्कसम्बद्धमेव अस्माकं लघुप्रचारचलच्चित्रम् एतत्। ब्राजील देशे सविशेषं जायमानः अस्ति संस्कृतस्य अथ भारतीय संस्कृतेः अपि प्रचारः। भारत सर्वकारस्य उच्चशिक्षा मन्त्रालयेन IKS डिविजन इत्यस्य स्थापना कृता। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।